अथ राहुस्तोत्रम्। ॐ राहुर्दानमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदाक्रोधी चन्द्रादित्यविवर्धनः रौद्रो रुद्रप्रियो दैत्यस्वरभानुर्भानुभीतिदः करः राजः सुधापायी राकातिथ्यभिलाषकः कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः विद्युन्तुदः सिंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्रीरक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः य पठेत् महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठते स्तोत्रमुत्तमम् शतनं पठतेद्यस्तु जीवेद्वर्षशतं नराः। श्रीराहुस्तोत्रम्। राहुग्रहार्पणमस्तु।